ॐ नमो भगवते वासुदेवाय। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरवे सर्वलोकानां विषये विषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। जन्माद्यस्य यतोऽन्वयातितरतच्चार्तेष्वभिघ्नस्वराट् तेने ब्रह्मकृताय आदिकवये मुह्यन्ति यत्सूरयः। तेजो वारिमृदां यदा विनिमयो यत्र सर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। धर्मप्रोञ्जितकैतवोऽत्र परमो निर्मत्सराणां सदा वेद्यं वास्तवमत्र वस्तु शिवदं तावत्रयोन्मूलनम्। श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवदुत्यते द्रगदभिः शुश्रूषुभिस्तक्षणात् निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरगो रसिका भुवि भावुकाः। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरककादर आजुगाव पुत्रेति तन्मयतयोतरवो विनीतु तं सर्वभूतहृदयं मुनिमानतोऽस्मि। यस्वानुभावमखिलश्रुतिसारमेघम् अध्यात्मदीपमदितितीर्षदां तमोदं संसारिणां करुणयाः पुराणगुह्यं तं व्याससूनुमुपयामि गुरुमुनीनां मूगं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवं। यं ब्रह्मा वरुणेन्द्ररुद्रमरुतस्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमभोवनशदैर्गायन्ति यं सामगाः। ध्यानावस्थितगद्गदेन मनसा पश्यन्ति यं योगिनो यस्यान्दं न विदुःसुर असुरगणा देवाय तस्मै नमः। कोमलं कूजयन् वेणुं श्यामलोऽयं कुमारकः वेदवेद्यं परं ब्रह्म भासतां पुरतो मम भूतेर्महद्भिर्य इमा पुरो विभु निर्माय चेदे यदमूषु भूरुषः भुङ्क्ते गुणान् षोडश षोडशात्मकः सोऽलं कृष्ण भगवान् भजांसि मे सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेवदे तापत्रय विनाशाय हरे कृष्णाय वयं नमः। अद सप्तदशोऽध्यायः। श्रीशुक उवाच यतश्चान्दर्हितो नन्द तस्यै कृत्वा दिशे नमः विद्याधरश्चित्रकेतु चचार गगने चरक सलक्षं वर्षलक्षाणाम् अव्याहतबलेन्द्रियः स्तूयमानो महायोगी मुनिभिः सिद्धचारणैः कुलाचलेन्द्रद्रोणेषु नानासङ्कल्पसिद्धिषु रेमे विद्याधरस्त्रीभिर्गापयन् हरिमीश्वरम् एकदा स विमानेन विष्णुदत्तेन भास्वदा गिरिशं सदृशे गच्छन् परीदं सिद्धचारणैः आलङ्घ्याङ्गीकृतां देवीं बाहुना मुनिसंसदि उवाच देव्या शृण्वत्या जकासोचैस्तदन्दिगे चित्रकेतुरुवाच एष लोकगुरुः साक्षात् धर्मं वक्ता शरीरिणाम् आस्ते मुख्यसभायां वै मिथुनी भूय भार्ययां जडाधरतीव्रतपा ब्रह्मवादिः सभापतिः अङ्गीकृत्य स्त्रियं चास्ते गदह्री प्राकृतो गता प्रायश प्राकृताश्चापि स्त्रियं रगसि बिभ्रति अयं महाव्रतधरो बिभर्ति सदसि स्त्रियं श्रीशुक उवाच भगवानभितच्छ्रुत्वा प्रहस्यागादन्तिर्नृपा तृष्णीं बभूव सदसि सभ्याश्च तदनुव्रताः इत्यातद्वीर्यविदुषी ब्रुवाणे बह्वशोभनं रुषाहद्देवि दृष्टाय निर्जिदात्माभिमानिने पार्वत्युवाच अयं किमदिनाद् लोके शास्तादण्डधर प्रभुः अस्मद्विदानां दुष्टानां निर्लज्जानां च विप्रविकृत् न वेदधर्मं किल पत्न्योनिः न ब्रह्मपुत्रा भृगुनारदाद्याः न वै कुमारकपिलो मनुश्च येनो निषेदन्त्यतिवर्तिनं हरम् येषामनुध्येयपदां च युग्मं जगद्गुरुं मङ्गलमङ्गलं स्वयं यक्षत्रबन्धुपरिभूय सूरेन् प्रशान्ति दृष्टतदयं हि दण्ड्यः न्यायम् अर्हति वैकुण्ठ पादमूलोपसर्पणम् सम्भावितमदिस्तब्धः साधुभिः पर्युपासितम् अदपापीयसीं योनि असुरीं याहि दुर्मदे यदेह भूयो महतां न कर्ता पुत्र किल्बिषम् श्रीशुक उवाच
एवं सप्तचित्रकेतुर्विमानावर्युह्य सः प्रदमामास सतीं मूर्ध्ना नम्रेण भारत चित्रकेतुरुवाच प्रतिगृह्णामि ते शापम् आत्मयोऽञ्जलिनाम्बिके देवैर्मर्त्याय यत् प्रोक्तं पूर्वदिष्टं हि तस्य तत् संसारचक्र एतस्मिन् जन्तुरज्ञानमोहितः भ्राम्यन् सुखं च दुःखं च भुङ्क्ते सर्वत्र सर्वदा नैवात्मानपरिश्चापि कर्ता स्यात् सुखदुःखयोः कर्तारं मन्यते प्राज्ञ आत्मानं परमेव च गुणप्रवाह एतस्मिन् कस्याबक्कोऽन्वनुग्रहः कस्वर्गो नरकः को वा किं सुखं दुःखमेव वा एकसृजति भूतानि भगवानात्ममायया येषां बन्धं च मोक्षं च सुखं दुःखं च निष्कलः न तस्य कश्चिदयिदप्रतीपो न स्नादि बन्धुर्न परो न च स्वः समस्य सर्वत्र निरञ्जनस्य सुखेन रागः कुत एव रोहः तदा वितच्चक्ति विसर्ग येषां सुखाय दुःखाय हिताय बन्धाय मोक्षाय च मृत्युजन्मनोः शरीरिणां संसृतये कल्पते अधप्रसादयेन त्वां शापमोक्षाय भामिनि यन्मन्यसे असाधुक्तं मम तत्क्षम्यतां सतीं श्रीशुक उवाच इति प्रसाद्य गिरिशौ चित्रकेतुरदिन्दमां जगामस्वं विमानेन पश्यतो समयत्तोस्तयोः ततस्तु भगवान् रुद्रो रुद्राणीमिदमब्रवीत् देवर्षि दैत्यसिद्धानां पार्षदानां च शृण्वतां श्रीरुद्र उवाच दृष्टवत्यस्य शुश्रोणि हरेरद्भुतकर्मणः माहात्म्यं भृत्यभृत्यानां निष्प्रसृहानां महात्मनां नारायणः परा सर्वे न कुतश्चन बिभ्यति स्वर्गापवर्गनक्षेपि तुल्या तद्दर्शिनः देहिनां देहसंयोगात् द्वन्द्वानीश्वरलीलया सुखं दुःखं मृतिर्जन्म शापोऽनुग्रह एव च अविविवेककृतः पुंसा हृत्तभेद इवात्मनि गुणदोषविकल्पश्च विदेवस्रजवत्कृतः वासुदेवे भगवति भक्ति उद्वहतां नृणां ज्ञानवैराग्यवीर्याणां नेकः कश्चित् व्यपाश्रयः नाकं विरिञ्जो न कुमारनारदौ न ब्रह्मपुत्रा मुनयः सुरेशाः विदामयस्येहिदमंशकांशका न त्वत्स्वरूपं पृथगीर्षमानिनः न ह्यस्यास्ति प्रियः कश्चिन्न प्रियः स्वपरोऽपि वा आत्मत्वा सर्वभूतानां सर्वभूतप्रियो हरिः तस्य चायं महाभाग चित्रकेतुर्प्रियोऽनुगः सर्वत्र समदृक्षान्तो हि अहं चैवाच्युतप्रियः तस्मान् विस्मयं कार्यः पुरुषेषु महात्मसु महापुरुषभक्तेषु शान्तेषु समदर्शिषु श्रीशुक उवाच इति श्रुत्वा भगवतः शिवस्योमाभिभाषितं बभूव शान्तधीराजन् देवी विगतविस्मया इति भागवतो देव्याः प्रदिशल्पुमलन्दमः मूर्धना सञ्जगृहे शापम् एतावत्सानुदक्षिणं जज्ञे तुष्टदक्षिणाग्नौ दानवीं योगमाश्रितः वृत्र इत्यभिविख्यातो ज्ञानविज्ञानसंयुतः एतत्ते सर्वमाख्यातां यन्मानं त्वं परिपृच्छसि वृत्रस्यासुरजाते च कारणं भगवन्मदेः इतिहासि ममं पुण्यं चित्रकेतोर्महात्मनः माहात्म्यं विष्णुभक्तानां श्रुत्वा बन्धात् विमुच्यते य एतत् प्रातरुद्धाय श्रद्धया वाक्यतः पठेत् इतिहासं हरिं स्मृत्वा स याति परमां गतिम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे चित्रकेतो शापो नाम सप्तदशोऽध्यायः सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द